ஸ்ரீமன் நாராயணீயம் தசகம் 86 சால்வாதி வதக பாரத யுத்தம் ச. சால்வன் முதலியவர் வதமும் பாரதப் போரும். ஸ்ரீஹரயே நமக. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. சால்வோ பைஷ்மி விவாகே யதுபல விஜிதச்சந்திரச்சூடாத்விமானம் விந்தன் சௌபம் சமாயி त्वयि वसति कुरुं त्वत्पुरीमभ्यभाङ्क्षीत् प्रद्युम्नस्तं निरुन्दन्निखिल यदुभटैर्न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः 27. तावत् त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्दा स च किल गदया शार्ङ्गमभ्रंशयत्ते माया तातं व्यहिंसेदपि तव पुरतस्तत्त्वयापि क्षणार्धं नाज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेधीत् क्षिप्त्वा सौभं गदाचूर्णितमुदकनिधौ मङ्क्षु साल्वेऽपि चक्रेण उत्कृत्ते दन्तवक्त्रः प्रसभमभिपतन् अभ्यमुञ्चद् गदां ते कौमोदक्या हतोऽसावपि सुकृत निधिश्चैद्यवत् प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसा मोक्षणार्थोऽवतारः त्वय्यायाते तजाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्या सकरुणमकृताश्चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वांशज मुनिचकित द्रौपदी चिन्तितोत प्राप्तः शाकान्नमश्नन् मुनिगणमकृतास्तृप्तिमन्तं मणान्ते युद्धोद्योगे मन्त्रे मिलति सति वृतः फल्गुणेन त्वमेकः कौरव्ये दत्त सैन्य करिपुरमगमो दौत्यकृत् पाण्डवार्तं भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतो भूः जिष्णोस्त्वं कृष्णसूत खलु समरमुखे बन्धुगाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्यये कोऽयमात्मा को वद्यः कोऽत्र हन्ता तदिह वदभयं प्रोज्य मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमणयता दर्शयन् विश्वरूपम् भक्तो तं सेत भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दत्ययुत समधिकं प्राप्त साधे च पार्थे निःशस्त्रत्व प्रतिज्ञां विजगदरिवरं धारयन् क्रोधशाली वादावन् प्राञ्जलिं तं नतशिरसमतो वीक्ष्य मोदादपागाः युद्धे द्रोणस्य हस्तिस्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्या दत्तचक्रस्थगितरविमखः प्रार्थयत् सिन्धुराजं नागास्त्रे कर्णमुक्ते क्षितिमवणमयन् केवलं कृत्तमौलिं तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत् युद्धादौ तीर्थगामी सकलु खलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूतक्षयकृदत सुतं तत्पदे कल्पयित्वा यज्ञग्नं बल्वनं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीम दुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते संसुप्त द्रौपदेय क्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समकृत विजयो मौलिरत्नं च जह्रे उच्चित्यै पाण्डवानां पुनरपि च विशत्युत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्र किल जठरमगाश्चक्रपाणिर्विभोत्वं धर्मौघं धर्मसूनोरभिददखिलं चन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कल ब्रह्म भूयं संयाज्याताश्वमेधैस्त्रिभिरतिमहितै धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्. श्रीहरये नमः. गोपिका जीवनस्मरणं गोविन्द गोविन्द.